श्रीभद्रलक्ष्मीस्तवम्। श्रीदेवी प्रथमं नाम, द्वितीयामृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं लोकसुन्दरी, पञ्चमं विष्णुपत्नी च, षष्ठं स्याद्वैष्णवी तथा सप्तमं तु वरारोह, अष्टमं हरिवल्लभा, नवमं सार्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं तु लक्ष्मी स्यात्, द्वादशं श्रीहरिप्रिया, श्रीपद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादशा प्रातः सुधतरा पठन्ति सततं सर्वान् लभते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतत्।